ನಮಸ್ಕಾರ ನನ್ನ ಹೆಸರು ರಶ್ಮಿ ರವಿ ಮರಾಠಿ ಸಾವಣಗೇರಿ ಯಲ್ಲಾಪುರ ತಾಲೂಕು ಪಲಿ ಸೇ ಶ್ರೀ ಶ್ರೀಭುವನಗಿರೀಶ್ವರಿ ಪಿ ಸೇ ದಯಿ ದಯದಿ श्रीभुवनगिरीश्वरि दयदि लीलालास्य विशेषविनोदिनिकालकालप्रियतत्त्वसुबोधिनिपालिसेदयदि दयदि उन्नतदा गिरिशृङ्गमन्दिरदि परिशो बसुतिः सन्नुतिगे कामित वा उन्नतदा गिरिशृङ्गमन्दिरके परिशो सन्नुतिगे कामित वा धन्यतया सारक्य दोरव सन्निध्यळु सदा मुकाम्बिके पालसे दयदी श्रीभुवनगिरीश्वरि पालसे दयदी नम्बि शरणादवर पाल जगदम्बे भक्तर बेम्बलके नी अभयवनु कोडुवे नम्बि शरणादवर पालिसुवे जगदम्बे भक्तर बेम्बलके नी अभयवनु कोडुवे

सुज्ञानप्रसादवै भुवनेश्वरी भुवनेश्वरी ताय सचराचर शुभपरिसरवदगिसिकाय शुभ परिसरवदगिसिकाय ध्येयशुद्धिनीडे दुरितदुपाय दूरमाडे ध्येयशुद्धिनीडे दुरितदुपाय दूरमाडे आया कालिवदगु बतुकचिन्तने अभयवकरुणसु पलसे दयदी श्रीभुवनगिरीश्वरि पालसे दयदी लास्य श्री कालकालप्रियतत्त्वसुबोधिनि पालिसेदयदि श्रीभुवनगिरीश्वरि पालिसेदयदि धन्यवादः